येनाक्षरसमाह्वायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं स्थानिवत्प्रकरणम् आरब्धं वर्तते, यत्र आदेशः स्थानिवत् स्यात् न तु स्थान्यलाश्रयविधौ इत्युक्त्वा, तदनन्तरं परनिमित्तकः आदेशः पूर्वविधौ कर्तव्ये स्थानिवद्भवति इति पुनः उक्त्वा स्थानिवद्भावं, तत्र तदपि अतिव्याप्तिं वारयितुं न पदान्तद्विर्वचन इति सूत्रम् आरब्धम्। इदानीं रूपादिदेशः क्रियते, एतावत्पर्यन्तं स्थानिवद्भावप्रकरणे कार्यादिदेशः कृतः, इदानीं रूपादिदेशः क्रियते। तत्सूत्रं दुर्वचनेचि इति सूत्रम्। अरे किमिदं दुर्वचने अजादेशः न स्थानिवद्भवति इति उक्तं खलु पूर्वं न पदान्तदुर्वचन इति, पुनः किमर्थमिदमुच्यते इति मनसि शङ्का आयाति। तत् अग्रे यथा यथा ग्रन्थे तत्र स्फुटीभवति। दुर्वचने अचि, अत्र पदविभागः कथं? दुर्वचने इति अचि इति, दुर्वचने इति अचि इति च समानाधिकरणे सप्तम्यो इत्युक्ते दुर्वचने अचि इति परस्परं विशेषण विशेष्यभावविशिष्टौ इत्यर्थः। तत्र अच् विशेष्यः, दुर्वचनं विशेषणं, दुर्वचनविशिष्टं यः अच् इत्यर्थः तस्मिन् परे। दुर्वचनविशिष्टः यः अच् तस्मिन् परे अथवा तन्निमित्ते अजादेशः दुर्वचने कर्तव्ये स्थानिवत्ना इति सूत्रार्थः अग्रे भवति। अत्र किं किं नास्ति इति चेत् न इति निवृत्तं, न इति न अनुवर्तते, स्थानिवदादेशः इति अनुवर्तते, आदेशः स्थानिवद्भवति इति अनुवर्तते, अच् इति च अनुवर्तते। पश्यामः का वृत्तिः। दुर्वचननिमित्ते अचि अजादेशः स्थानिवद्भवति दुर्वचने एव कर्तव्ये इति वाक्यार्थः सूत्रार्थः। दुर्वचननिमित्ते अचि अजादेशः स्थानिवद्भवति, दुर्वचनस्य निमित्तं स्यात्, अजादिप्रत्ययः दुर्वचनस्य निमित्तं स्यात्, तदा किं भवति? तस्मिन् परे दुर्वचननिमित्ते अजादौ प्रत्यये परे किं भवति? अजादेशः स्थानिवद्भवति कदा? दुर्वचने एव कर्तव्ये, दुर्वचनकरणवेलायां भवति, अन्यदा न इत्यर्थः। अत्र पश्यन्तु एकम् उदाहरणं पश्यामः, यत्र इदं सर्वं स्फुटं भवति। उदाहरणं पपतुः इति उदाहरणमेकं। पपतुः इति कस्य धातोः रूपमिदम्? पतुल् इति न, पा इति धातोः, पापाने अथवा पारक्षणे, पापाने अथवा पारक्षणे। अस्य लिट्लकारस्य इदं रूपम्। अत्र किं भवति? पा प्लस् अतुस् इति स्थितिः, लिट्लकारस्य द्विवचनम्। अग्रे किं भवति? अतुस् प्रत्ययः कित् अस्ति, एवं वा? असंयोगात् लिट्कित् इति अतुस्प्रत्ययः कित्, तस्मिन् इति परतः आतोलोप इटि च इति आकारस्य लोपः जायते। पा इत्यत्र योजम् आकारः विद्यते, सः अजादौ किति किं भवति? लुप्यते। अजादौ किति आकारस्य लोपः, एवं च पु अतुस् इति स्थितिः, आकारः लुप्तः। इदानीम्
अयम अतुस कहा इति चेत लिट्लकारस्य आदेशः एवं वा लिडादेशः अतुस इदानीं लिटि परतः इति धातोर अनभ्यासस्य इति दुर्वचनं प्राप्नोति एवं वा लिटि परतः दुर्वचनं प्राप्नोति दुर्वचनं कस्य भवति धातोः भवति लिटि धातोः तत्र एकं अयम अंशः वर्तते यत् अजादेः द्वितीयस्य प्रथमस्य एकाचः द्विवचनं भवति इति उच्यते एकाचो द्वे प्रथमस्य अजादेः द्वितीयस्य इति सूत्रम् एवं वा यदि धातुः हलादिः तर्हि तस्य प्रथम एकाचः द्विवचनं भवति इति उच्यते अत्र धातुः कः पा लुप्ते पु आकारे लुप्ते पु इति रूपं धातुः तस्य धातोः द्विवचनं प्राप्नोति परन्तु अत्र अजेव नास्ति एवं वा अजेव नास्ति अरे परनिमित्तकः अजादेशः पूर्वविधो कर्तव्ये स्थानिवत् इति वक्तुं शक्यते वा अत्र अतुस् निमित्तकः आकारलोपः सः पूर्वविधो कर्तव्ये द्विर्वचनविधो कर्तव्ये स्थानिवत् भवति इति कृत्वा अत्र वक्तुं शक्यते वा अचः परस्मिन् पूर्वविधौ न शक्यते महोदय परनिमित्तकः अजादेशः आकारलोपः पूर्वविधिः अस्ति वा पकारस्य द्विर्वचनम् परन्तु किं द्रष्टव्यमत्र केवलस्य पकारस्य द्विर्वचनं नैव प्राप्नोति खलु आकारसहितस्यैव द्विर्वचनं प्राप्नोति यदि आकारः नास्ति अजेव नास्ति केवलस्य पकारस्य द्विर्वचनं न क्रियते अत्र अतः अचः परस्मिन् पूर्वविधौ इति न घटते यदि तन्नास्ति तर्हि नपदान्तद्विर्वचन इति सूत्रमपि न प्रवर्तते खलु अचः परस्मिन् पूर्वविधौ इति सूत्रेण यदि केवलस्य पकारस्य द्विर्वचनं क्रियते तर्हि अचः परस्मिन् पूर्वविधौ इति आपतति यस्य निषेधं कर्तुं नपदान्तद्विर्वचन इति कर्तुं शक्यते परन्तु अत्र नपदान्त इति सूत्रमपि न भवति कुतः अचः परस्मिन् इत्येव न सङ्गच्छते अत्र केवलस्य पकारस्य द्विर्वचनं न क्रियते इष्यते किं केवलस्य पकारस्य द्विर्वचनं नेष्यते प प इति अकारसहितस्यैव धातोः स्वरूपे स्थितस्य पा इति रूपस्यैव द्विवचनम् इष्यते तत् सः अकारः लुप्तः इदानीं किं कर्तव्यं द्विर्वचननिमित्तकः अयम् अजादिप्रत्ययः अस्ति वा एवम् अयम् अजादिप्रत्ययः द्विर्वचनस्य निमित्तम् अस्ति वा लिटिधातोरनभ्यासस्य लिटिधातोरनभ्यासस्य एवं च अजादिप्रत्ययः कीदृशः अस्ति अयं द्विर्वचनस्य निमित्तम् अस्मिन् परे यो अजादेशः द्विर्वचननिमित्तकः यः प्रत्ययः तस्मिन्नेव परे यः अजादेशः सः स्थानिवद् भवति कदा द्विर्वचने कर्तव्ये द्विर्वचने कर्तव्ये स्थानिवद् भवति इत्युक्ते इदानीं लिटिधातोरनभ्यासस्य इति द्विर्वचने कर्तव्ये स्थानिरूपं स्थाने कः आ एवं वा आकारः स्थानि तस्य स्थाने आदेशः लोपः अतः स्थानिवद् भवति इत्युक्ते स्थानिरूपमेव प्राप्नोति द्विर्वचनेति द्विर्वचननिमित्तकः अजादिः प्रत्ययः एवं वा द्विर्वचनस्य निमित्तमेव अस्ति इदं द्विर्वचननिमित्तम् अजादिप्रत्ययः तस्मिन् परे यो अजादेशः सः अजादेशः द्विर्वचने कर्तव्ये स्थानिवद् भवति पापा इति द्विर्वचनं भवति अवगतं वा केवलं द्विर्वचनकर्तव्ये एव स्थानिवद्भावः द्विर्वचनस्य अनन्तरं किं भवति अस्य आकारस्य पुनः लोपः जायते उत्तरखण्डस्य आकारस्य लोपः जायते अवगतं वा महोदय पूर्वस्मिन् सूत्रे दन्तदुर्वचनवरेलोप तस्मिन् सूत्रे
निषेधस्य निषेधं सूत्रं वा एतत् सत्यं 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 न प्राप्तेः निषेधसूत्रं पूर्वं स्थानिवत् आदेशः इति प्राप्तम् अनल्विधौ निषिद्धं पुनः अचस्थानम् इति प्राप्तं तस्य स्थानभावस्य पुनः निषेधः एवञ्च अत्र अचःपरस्मिन्निति न प्राप्नोति कुतः तस्यैव दुर्वचनं क्रियते खलु आकारस्यापि दुर्वचनं क्रियते अत्र तत्र दुर्वचनस्य उदाहरणं किमासीत् दध्यत्र मध्वत्र खलु दध्यत्र मध्वत्र इत्यत्र दकारस्य दुर्वचनं प्राप्ति दुर्वचनस्य प्राप्तिरासीत् तत्र अजादेशः कुत्र आसीत् यणादेशः अजादेशस्य अजादेशात् पूर्वं यर् तस्य दुर्वचनं प्राप्नोति स्म खलु तत्र अजादेशः स्थानिवत् न भवति इति उक्तं पूर्वत्र अत्र तस्यैव आकारस्य दुर्वचनम् इष्यते आकारसहितस्य व्यञ्जनस्य दुर्वचनम् इष्यते खलु अतः नूतनतया आरभ्यते इदं सूत्रं दुर्वचने कर्तव्ये दुर्वचननिमित्तकः अजादेशः किं न भवति किं भवति स्थानिवत् भवति दुर्वचनमात्रे कर्तव्ये केवलं दुर्वचनकर्तव्ये एव स्थानिवत् भवति अनन्तरं दुर्वचनस्य अनन्तरं तत् आकारः लुप्यते स आकारः अत्र यः द्वितीयः आकारः सः लुप्यते केवलं दुर्वचनमात्रे कर्तव्ये स्थानिवत् भवति स्थानिरूपं प्राप्नोति दुर्वचने कृते आकारः पुनः गच्छति पुनः आतोलोप इति चेत् न कर्तव्यम् अत्र अवगतं वा इदानीं दुर्वचने अचि इति समानाधिकरणे सप्तम्यम् दुर्वचने इत्यत्र या सप्तमी अचि इत्यत्र या सप्तमी स विशेषविशेषणभावे वर्तते इत्यर्थः समानाधिकरणे सप्तम्यो इत्यत्र तत्र अचि विशेष्यः दुर्वचनं विशेषणं कीदृशः अच् इति चेत् दुर्वचनविशिष्टः अच् अरे दुर्वचनम् अच् कथं भवति अच् दुर्वचनम् इति वक्तुं शक्यते वा विशेषणविशेषभावस्य च प्रयोजनं दुद्यूषति इत्यत्र प्रत्युदाहरणे दर्शयिष्यति भवति कथं पुनः अच् दुर्वचनशब्देन उच्यते इति चेत् दुर्वचननिमित्तत्वात् दुर्वचनम् अनेन भवति अनेन अच दुर्वचनं भवति अथवा अस्मिन् अचिपरे दुर्वचनं भवति इदं निमित्तम् अच् निमित्तं दुर्वचनस्य इति कारणेन निमित्तमेव दुर्वचनशब्देन उच्यते अचन्निमित्तीकृत्य दुर्वचनं भवति अतः अचैव दुर्वचनम् इति उच्यते अवगतं वा प्रत्ययम् अथवा अजादिप्रत्ययं निमित्तीकृत्य दुर्वचनम् उच्यते यथा तत्र अतुस् अतुस् प्रत्ययं निमित्तीकृत्य दुर्वचनं भवति खलु अतः तं प्रत्ययमेव दुर्वचनमिति उच्यते अवगतं वा लास्ट् पॉइंट तं प्रत्ययमेव द्विवचनम् इत्यशब्देन उच्यते इदानीम् अचि इत्यस्य विशेषणं दुर्वचनम् इति दुर्वचने अचि अचि कीदृशे अचि दुर्वचने अचि दुर्वचनविशिष्टः अच् इत्यर्थः कथं दुर्वचनः अच् प्रत्ययस्य अजादिप्रत्ययस्य विशेषणं कथं भवितुं शक्यते दुर्वचनं तु धातोः भवति खलु प्रत्ययस्य दुर्वचनम् इति विशेषणं कथं स्यात् इति प्रश्नः धातोः दुर्वचनं यस्य भवति सः धातुः इति वक्तुं शक्यते कुतः इति चेत् क्वचित् द्युत्वं न भवति क्वचित् द्युत्वं भवति अतः दुर्वचनविशिष्टः धातुः इति वक्तुं शक्यते परन्तु दुर्वचने अचि इति प्रत्ययस्य कथं विशेषणमिदम् इति प्रश्नः तेषाम् अवगतं वा अतः उच्यते
दुर्वचन दुर्वचन तबत् प्रत्यय से नवती परंतु प्रत्यय परे दुर्वचन अथवा प्रत्यय निमित्तीकृत्य दुर्वचन अतः यन्निमित्तं दुर्वचनम तत् निमित्तमेव दुर्वचन शब्देन उच्यते। अरे एवं व्यवहारः अस्ति वा एतस्ति कथं भवतिः तन्निमित्तत्वात् तात् शब्दं यथा आयुर्घृतम् आयुर्घृतम् सॉरि घृतम् इति जातं तत्र क्षम्यतां तत्र आयुर्घृतम् इति आयो आयोः वर्धनं केन भवति घृतसेवनेन भवति घृतनिमित्तम् आयोः वर्धनम् अतः घृतमेव आयुशब्देन उच्यते। अवगतं वा घृतसेवने घृतसेवनेन आयोः वृद्धिर्भवति अतः घृतनिमित्तत्वात् घृतनिमित्तत्वात् आयुवर्धनस्य घृतशब्दः एव आयुशब्देन उच्यते घृतमेव आयुशब्देन उच्यते घृतमेव आयुशब्देन उच्यते आयुः घृतम्। अत्र यस्य निमित्तं यदस्ति तत् तच्छब्देन उच्यते तन्निमित्तत्वात् ताच्छब्दम् इति। एवम् अजादौ प्रत्यये परे दुर्वचनं भवति अजादौ प्रत्यये अतः अजादिप्रत्ययं निमित्तीकृत्य दुर्वचनं भवति अतः अजादिप्रत्ययमेव दुर्वचनशब्देन उच्यते। दुर्वचने इति अचीत्यस्य विशेषणम् इदानीं सम्पद्यते। अवगतं वा इदानीं सूत्रार्थः इदानीं स्पष्टः भवति कथं किमिति अजादिदुर्वचन प्रत्ययं निमित्तीकृत्य नाम दुर्वचनस्य निमित्तं यदि अजादिप्रत्ययः भवति तदा यः अजादेशः अथवा तस्मिन् परे यः अजादेशः सः स्थानिवत् भवति कदा दुर्वचने कर्तव्ये। अवगतं वा परसप्तमी च इयं विशिष्टदादावग्रहणे इति अजादौ इति द्रष्टव्यम् अजादौ दुर्वचने परे परस्मिन् इति प्रकृतत्वात् परस्मिन् अजादौ इति गम्यते अतः परस्मिन् परस्मिन् इत्यपि अनुवर्तते अतः अजादौ दुर्वचननिमित्ते अजादौ प्रत्यये परे परस्मिन् यः अजादेशः सः दुर्वचने कर्तव्ये स्थानिवद् भवति इति सूत्रार्थः। अवगतो वा सूत्रार्थः एतत् सर्वं कुत्र लभ्यते इति चेत् न्यासे न्यासकारः एवं सर्वं वदति न्यासे एतानि वाक्यानि सन्ति वृत्तिं पुनः पश्यामः। वृत्तो विशेषः किमस्ति दुर्वचननिमित्ते अजादेशः स्थानिवद् भवति दुर्वचने एव कर्तव्ये इति वृत्तिः दुर्वचननिमित्ते अचि दुर्वचने अचि दुर्वचननिमित्ते अचि किं भवति यो अजादेशः स्थानिवद् भवति दुर्वचने एव कर्तव्ये इति सूत्रम्। वृत्तौ पश्यन्तु दुर्वचन इति अत्र पुनः दुर्वचने इति द्वितीयवारम् एकवारं दुर्वचननिमित्ते इति उच्यते अन्यथा अन्यस्मिन् सन्दर्भे दुर्वचने एव कर्तव्ये इति उच्यते दुर्वचने दुर्वचने इति द्विवारम् उच्यते वृत्तौ एवं वा म्यूट् न कृतवन्तः इति मन्ये शब्दः श्रूयते तत् कृपया म्यूट् कुर्वन्तु इदानीं श्रूयते वा इदानीं भवतु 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 सर्वे यदि म्यूट् कुर्वन्ति तर्हि स शब्दः न श्रूयेत मन्ये। इदानीं वृत्तौ तावत् द्विवारं दुर्वचनशब्दः आयाति सूत्रे तावत् एकवारमेव दुर्वचनेचि इति एकवारमेव उच्यते दुर्वचनशब्दस्य प्रयोगः तत्र सूत्रे एकवारं वृत्तौ द्विवारं कथमिदं दुर्वचने इति यदि अचिशब्दस्य विशेषणं क्रियते दुर्वचने कर्तव्ये इति कथं पुनः
कथम तत्र व्याख्यानं क्रियते सूत्रे इति द्रष्टव्यं पश्यामः। यदि दुर्वचन निमित्तो अजादेश स्थानिवत् भवति सर्वस्याम अवस्थायां दुर्वचनात् उत्तरकालमपि स्यात्। वृत्तौ पश्यन्तु दुर्वचने इति शब्दः कस्य विशेषणम् इत्युक्तम् अचीत्यस्य विशेषणम् इत्युक्तम्। अजादौ दुर्वचन निमित्ते अजादौ प्रत्यये परे अजादेशः स्थानिवत् भवति इति एतावत् पर्यन्तमेव सूत्रार्थः स्यात्। परन्तु वृत्तौ किं करोति वृत्तिकारः दुर्वचने एव कर्तव्ये इति पुनः योजयति। दुर्वचने एव कर्तव्ये इति किमर्थम् एतद् योजयति इति चेत् यदि वृत्तौ अयम् अंशः नास्ति इति चेत् दुर्वचने एव कर्तव्ये इति नास्ति इति मन्यामहे। तदा किं भवति सूत्रार्थः दुर्वचननिमित्ते अचि अजादेशः स्थानिवत् भवति। दोषः कः यदि दुर्वचननिमित्तो निमित्ते अचि अजादेशः स्थानिवत् भवति सर्वस्याम् अवस्थायां दुर्वचनात् उत्तरकालमपि स्यात्। दुर्वचने कृते अपि आकारः श्रूयेत एवं वा किम् इष्यते दुर्वचनवेलायामेव स्थानिवद्भावः इष्यते अन्यदा नेष्यते। नाम दुर्वचने कृते स्थानिवद्भावः नेष्यते। उदाहरणं दृष्टं पपतुः इत्यत्र आकारस्य लोपे कृते दुर्वचनं न प्राप्नोति तदर्थं दुर्वचने चेति सूत्रस्य अवलम्बनं कृतं। तेन दुर्वचने कर्तव्ये आकारः स्थानिवद्भवति पापा इति द्युक्तं। द्वित्वे कृते द्वितीयखण्डस्य उत्तरवर्तिनः आकारस्य पुनः लोपः क्रियते पाप् अतुस् ह्रस्वः पपतुः इति रूपम् एवं वा। यदि दुर्वचने एव कर्तव्ये इति अयम् अंशः नास्ति सूत्रे तदा किं स्यात् दुर्वचननिमित्ते अचि इत्युक्ते अतुस् तस्मिन् परे अजादेशः आकारलोपः स्थानिवत् भवति। कियत्पर्यन्तं स्थानिवत् भवति सदा स्थानिवदेव तिष्ठति आकाररूपमेव तिष्ठति तस्य पुनः लोपः न करणीयः इति चेत् तदा पपतुः इति रूपं सिद्ध्यति वा पपातुः इति रूपं स्यात् अनिष्टरूपं स्यात्। अतः दुर्वचने एव कर्तव्ये स्थानिवद्भावः इष्यते। अतः वृत्तौ किमुक्तं यदि दुर्वचननिमित्ते अजादेशः स्थानिवद्भवति सर्वस्याम् अवस्थायां दुर्वचनादुत्तरकालमपि स्यात् इत्यत आह दुर्वचने एव कर्तव्ये अत्र वृत्तिं पश्यन्तु दुर्वचननिमित्ते अचि अजादेशः स्थानिवद्भवति दुर्वचने एव कर्तव्ये अयमंशः वृत्तिकारेण योजितः। तेन दुर्वचने दुर्वचनाद् ऊर्ध्वं दुर्वचनाद् उत्तरकालं तावत् स्थानिवद्भावः नास्ति। दुर्वचनवेलायां स्थानिवद्भावः भवति कृते दुर्वचने स्थानिवद्भावः न भवति। एवकारेण दुर्वचनक्रियाकालात् कालान्तरे स्थानिवद्भावस्य अभावं दर्शयति। दुर्वचने एव दुर्वचने एव कर्तव्ये इत्यत्र एवकारेण वृत्तिकारः किं दर्शयति इति चेत् दुर्वचनक्रियाकालात् कालान्तरे दुर्वचनक्रियाकालात् कालान्तरे नाम दुर्वचने कृते स्थानिवद्भावस्य अभावं यावत्पर्यन्तं दुर्वचनं क्रियते तावत्पर्यन्तं स्थानिवद्भावः भवति। दुर्वचनं यदा भवति द्वित्वं भवति सम्पद्यते तदा स्थानिवद्भावः नास्ति तद् स्थानिवद्भावस्य अभावं दर्शयति। एवकारेण दुर्वचनक्रियाकालात् कालान्तरे स्थानिवद्भावस्य अभावं दर्शयति एव इति शब्देन। दुर्वचने एव कर्तव्ये स्थानिवद्भवति दुर्वचने कृते स्थानिवत्तन इत्यर्थः। कथं पुनः एतद् लभ्यते यावता एकं दुर्वचनग्रहणं सूत्रे तावत् एकवारमेव दुर्वचने इति उक्तं पुनः दुर्वचने इति नोक्तं दुर्वचने दुर्वचने इति नोक्तं खलु तर्हि कथमिदं कथं पुनः एतद् लभ्यते दुर्वचननिमित्ते अचि दुर्वचने एव कर्तव्ये अजादेशः स्थानिवत् इति कथं द्विवारम् उच्यते। यः एकदुर्वचनं ग्रहणं यदस्ति एकं तत् अच् अचि इत्यनेन सः विशेषतः तस्य तेन अज् विशेषतः तर्हि पुनः दुर्वचने एव कर्तव्ये इति कथं लभ्यते इति चेत् एवं मन्यते
द्वितीयमपि द्विर्वचनग्रहणम् अनन्तरसूत्रादिह अनुवर्तते। नपदान्तद्विर्वचनपरे यलोप इत्यस्मात् सूत्रात् एकदेशस्य अनुवृत्तिः क्रियते इत्यर्थः। इत्युक्ते नपदान्त न इति एकं पदं, पदान्तद्विर्वचनपरे यलोप स्वर सवर्ण अनुस्वार दीर्घजश्चर् विधिषु इति एकं पदं खलु, तस्मात् पदात् अवयवः एकदेशः अवयवः द्विर्वचनं तस्य अनुवृत्तिः क्रियते। तथा कर्तुं न शक्यते वस्तुतः, परन्तु बलात् अपेक्षितमिति कारणेन द्विर्वचनम् इति पदम् अनुवर्तते। एवं मन्यते द्वितीयमपि द्विर्वचनग्रहणम् अनन्तरसूत्रादिह अनुवर्तते। अवगतं वा? तेन एकं द्विर्वचनपदम् अच् अचः विशेषणं जातम्। कीदृशे अचि इति चेत् द्विर्वचनविशिष्टे अचि अजादेशः स्थानिवद्भवति। कदा कर्तव्ये अथवा कदा भवति स्थानिवद्भावः? द्विर्वचने एव कर्तव्ये इति पुनः द्विर्वचनलाभः अनन्तरात् सूत्रात् एकदेशानुवृत्त्या सिद्ध्यति। अवगतं वा? रूपादिदेशश्च अयं नियतकालः। नियतकालः रूपादिदेशः इत्युक्ते कालस्य नियमनं कृतम्। एतावत् कालपर्यन्तं स्थानिवद्भावः भवति, काले अतीते स्थानिवद्भावः न भवति इति नियतकालशब्देन उच्यते। तेन कृते द्विर्वचने पुनः आदेशरूपम् एव अवतिष्ठते। पा इति आकारान्तः धातुः आसीत्, तस्य आकारस्य लोपः जातः आदेशः, तस्य आदेशे जाते द्विर्वचनं न प्राप्नोति। तत्प्राप्त्यर्थं द्विर्वचनप्राप्त्यर्थं द्विर्वचने चेति सूत्रम् आश्रितं, तेन द्विर्वचने एव कर्तव्ये स्थानिवद्भावः भवति इत्युक्ते स्थानिरूपः भवति आकाररूपः। पा पा इति द्विर्वचन कर्तव्ये द्विर्वचने कर्तव्ये नियतकालः अतिदेशः, तेन कृते आदेशे कृते द्वित्वे किं भवति? पुनरादेशरूपम्। आदेशो नाम पा इत्यस्य आकारलोपः एव आदेशः, आदेशरूपं तिष्ठति। अभ्यासे आकारः भवति, उत्तरखण्डे आकारस्य लोपः स्वयं जायते। पुनः तत्र आतो लोप इति चायते न प्रवर्तनीयं, स्वयं तत्र अतिदेशादेव तदपगच्छति। रूपादिदेशश्च अयं नियतकालः। नियतकालः इत्यस्य व्याख्यानं क्रियते, तेन कृते द्विर्वचने पुनरादेशरूपम् एव अवतिष्ठते इति। अवगतं वा? अस्तु, रूपादिदेशः इति उच्यते। कीदृशः अयं रूपादिदेशः? आदेशे स्थानिनः रूपमेव अतिदिश्यते कार्यार्थं। स्थानी कीदृशः अस्ति? पापा इत्यत्र आकाररूपः, तस्य स्थाने आदेशः जातः लोपरूपः अदर्शनरूपः। तस्य स्थाने पुनः स्थानिनः रूपम् इत्युक्ते आकारः एव पुनः अतिदिश्यते। अरे एवं किमर्थं क्रियते? आदेशे स्थानिनः रूपमेव अतिदिश्यते किमर्थं? कार्यार्थं। कृतेपि आदेशे अकृत इव भवति इदानीं खलु। रूपादिदेशो नाम किं? पूर्वम् आकारः आसीत् स्थाने, तस्य स्थाने आदेशः जातः लोपः, लोपे कृते पुनः स्थान्यरूपम् आपद्यते इति चेत् पुनः आकारान्तरूपं भवति इत्युक्ते आदेशः कृतोपि अकृत इव भवति। एवं वा? इदानीं प्रश्नः क्रियते, कृतोपि आदेशः अकृत इव भवति इति चेत् तर्हि किमर्थम् आदेशः क्रियते? तर्हि रूपादिदेशे आदेशस्य निषेधे वा को विशेषः? इदानीम् एवम् उच्यतां, द्विर्वचननिमित्ते अजादौ प्रत्यये आदेश एव न भवति इति उच्यताम्। किमर्थम् आदेशः भवति? पुनन्तः तस्य रूपं स्थानिरूपं पुनः प्राप्नोति, स्थानिरूपं प्राप्य पुनः कार्याणि कृत्वा पुनः गच्छति। एवं किमर्थं क्रियते? लोपमेव कुर्व नाम लोपो न भवति इत्येव उच्यताम्। द्विर्वचननिमित्ते अजादौ प्रत्यये अजादेशः न भवति इत्येव उच्यताम्। तर्हि रूपादिदेशे
आदेशस्य निषेधे कः विशेषः इति चेत् अयमस्ति विशेषः किम् आदेशनिषेधः यदि क्रियते आदेशनिषेधे जाते पुनः आदेशः न भवति इदानीं पापा अतुस्थिति स्थितिः द्विवचनकर्तव्ये नाम पा क्षम्यतां क्षम्यतां पा अतुस् इति स्थितिः तदा अतुसि प्रत्यये परे अजादौ प्रत्यये परे अजादेशो न भवति इति उच्यते तर्हि तदा किं स्यात् आकारस्य लोपः न स्यात् आकारलोपः न भवति इति उक्तं पुनः दुर्वचनं भवति दुर्वचने कृते पा पा अतुस्थिति जायते पुनः उत्तरखण्डस्य आकारस्य लोपः केन स्यात् किमुक्तम् अजादौ प्रत्यये परे दुर्वचननिमित्ते अजादौ प्रत्यये परे अजादेशो न इति उक्तम् एवं वा अजादेशो न इत्यनेन दुर्वचनं तु सिद्धं पुनः आकारलोपः न प्राप्नोति आदेशनिषेधे जाते दुर्वचनादि सर्वेषु कृतेषु दुर्वचन अभ्यासकार्याणि सर्वेषु कृतेषु किं भवति आदेशः पुनः न प्राप्नोति अयं दोषः आदेशनिषेधे रूपादिदेशे किं भवति नियतकालिकः अयं रूपादिदेशः आदेशे कृते दुर्वचनं दुर्वचने च कृत दुर्वचने च कृते पुनः आदेशः आकारलोपः आदेशनिषेधे तु रूपं पापातुः इति भवति हा पापातुः इति भवति पुनः आकारस्य लोपः न भवति खलु किमुक्तं दुर्वचननिमित्त अजादौ प्रत्यये परे अजादेशो न इति स्यात् एवं वा दुर्वचननिमित्ते अजादौ प्रत्यये परे अजादेशो न भवति इति सूत्रार्थः स्यात् तदा किं भवति अतुसि प्रत्ययः अतुस्प्रत्ययः कीदृशः दुर्वचननिमित्तकः अजादिप्रत्ययः तस्मिन् परे यो अजादेशः प्राप्नोति आकारलोपरूपः स न भवति इति उच्यते तदा किं स्यात् दुर्वचने कृते अपि स न स्यात् लोपः रूपादिदेशे किं भवति एकवारं स्थाने आकारान्तः तस्य स्थाने आदेशः लोपः पुनः दुर्वचने कर्तव्ये स्थानिवद्भवति इति कृत्वा पूर्वं स्थानिरूपम् आपद्यते पापा इति दुर्वचनकर्तव्ये एव कृते दुर्वचने स उत्तरखण्डस्य उत्तरे उत्तरवर्तिनः आकारस्य लोपः स्वयं जायते निवर्तते नियतकालिकः अयं तत्र टैमर् वर्तते आकारस्य अथवा स्थानिवद्भावस्य टैमर् वर्तते एतावत्पर्यन्तं दुर्वचनं नाम एतावत्पर्यन्तं स्थानिवद्भावः स्थानिरूपः दुर्वचने कृते तत् पुनः गच्छति आकारः गच्छति तेन पुनः आदेशः सिद्ध्यति रूपादिदेशे आदेशस्य निषेधे तावत् पुनः आदेशः न भवति आदेशः निषिद्धः यतः अवगतं वा अस्तु अस्य सूत्रस्य प्रयोजनं किम् आल्लोप उपधालोप नीलोप यण् अय् अव् आय् आवादेशाः प्रयोजनं दुर्वचने चेति सूत्रे सूत्रस्य एतानि प्रयोजनानि सन्ति आल्लोपे कृते दुर्वचनं उपधालोपे कृते दुर्वचनं नीलोपे कृते यणादेशे अयादेशे अवादेशे आयादेशे अवादेशे च दुर्वचनं सिद्ध्यति इति अस्य सूत्रस्य उदाहरणानि सन्ति एकैकशः पश्यामः आल्लोपस्य पपतुः इति उदाहरणं यथा पूर्वं दृष्टम् अत्र पा धातोः लिट् प्रथमपुरुषद्विवचनं पा अतुस् आतोलोप इटि च अत्र आकारलोपः जातः दुर्वचनं न प्राप्नोति स्म इटि धातोरनभ्यासस्य इति अतः दुर्वचने इति सूत्रम् आश्रीयते तेन आल्लोपः स्थानिवद्भवति प इत्यस्य स्थाने यः पा इति आकारः पुनः दुर्वचने एव कर्तव्ये स्थानिवद्भवति इति पा अतुस् इति जायते पुनः तस्य अभ्यासस्य ह्रस्वः भवति पपतुः इति रूपम् एवं वा द्वित्वं प्रथमेकाचः इति उच्यते आल्लोपे कृते तन्न प्राप्नोति इति रूपादिदेशः आश्रीयते स च नियतकालिकः दुर्वचने एव स्थानिरूपं कृते द्वित्वे आदेशरूपम् अवतिष्ठते अवगतं वा
आम महोदय इदम् आल्लोपस्य उदाहरणम् आकारलोपस्य उदाहरणम् पपतुः इति किमुक्तम् आल्लोपः पपतुः पपुः पपुः उस् प्रत्ययः नल् अतुस् उस् पपौ पपतुः पपुः पपौ इति उदाहरणं नास्ति पपौ पपतुः पपुः इत्यत्र आतौ लोप इडि चेति लोपः भवति आतौ लोप इडि चेति आकारलोपे कृते तस्य स्थानिवद्भावात् एकाचः इति द्विर्वचनं न भवति सोरि द्विर्वचनं भवति इदानीम् एकाचोद्वे प्रथमस्य इति एकाचः द्विर्वचनम् उच्यते तदिदानीं सिद्ध्यति स्थानिवद्भावेन अस्तु आल्लोप उपधालोप उपधालोपस्य उदाहरणं जघ्नतुः इति जघ्नतुः इत्यत्र किं भवति धातुः हन् अनन्तरं लिट् प्रथमपुरुषद्विवचनं रूपं कथं भवति प्रथमपुरुषस्य एकवचनस्य हन् धातोः हन्ति हन् धातोः लिट् लिट्लकार लिट् लिट्लकार ओके जघान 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 जघ्नतुः इति रूपं जघान जघ्नतुः जघ्नुः इति तत्र जघ्नतुः इति उदाहरणम् अत्र अत्र किं भवति हन धातोः अतुस् प्रत्ययः गम हन जन अनङि इति सूत्रेण उपधायाः अकारस्य लोपः जायते अत्र हन् उच्यते खलु गम हन हन धातोः उपधायाः लोपो भवति अजादौ किति अयम् अतुस् प्रत्ययः कित् अस्ति अजादिरपि अस्ति एवं वा असंयोगाल्लिट् कित् अजादिप्रत्ययः कित् अस्ति अतः उपधालोपः जायते ह न अतुस् इदानीं लिटि धातोरनभ्यासस्य इति दुर्वचनं प्राप्नोति भवति वा अजेव नास्ति धातुमध्ये अजेव नास्ति न प्राप्नोति अतः प्रापणार्थं दुर्वचनेचि इति सूत्रम् आश्रियते तत्र आल्लोपः इति उक्तम् उपधालोपः स्थानिवद् भवति अत्र दोषः टङ्कणे दोषः जातः अत्र उपधालोपः स्थानिवद् भवति अकारलोपः यः अस्ति सः स्थानिवद् भवति तेन दुर्वचनवेलायां द्वित्वं नाम स्थानिवद् भवति हन् ह्न अतुस् अभ्यासकार्याणि इत्युक्ते हलादिशेषः अग्रे किं भवति हकारस्य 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 अभ्यासे चर्च अभ्यासे विद्यमानस्य कवर्गस्य हकारस्य च चवर्गादेशो भवति हकारेण चतुर्थः झ झ तदनन्तरम् अभ्यासे चर्च चर्च ज हन् अतुस्थिति स्थितिः हन् अतुस्थिति स्थितिः अस्य उत्तरखण्डस्य हकारस्य किं भवति हो हन्तेरनन्येषु इति सूत्रं वर्तते हन्तेः हकारस्य हन्तेः हः हः इति षष्ठी हन्तेः हकारस्य नकारादे कुत्वं भवति कवर्गादेशो भवति कदा इति णिति नकारे च परे इदानीम् उपधालोपे कृते नकारः अस्ति वा नकारे परे किं भवति नकारस्य कुत्वं कुत्वं भवति कुत्वं नाम हकारेण चतुर्थः घकारः जघ्नतुः इति रूपम् अत्र उपधालोपः यः जातः सः स्थानिवद्भवति केवलं द्विर्वचनवेलायां जघ्नतुः तदेव उच्यते अत्र उपधालोपः जघ्नतुः जघ्नुः गमहन जन खन घसाम् इति उपधालोपे कृते अनचकत्वात् दुर्वचनं न स्यात् अस्माद् वचनात् भवति अवगतं वा जघान जघ्नतुः जघ्नुः अस्माद् वचनात् नाम दुर्वचनेचि इति वचनात् रूपादिदेशात् अनचकत्वस्य पुनः स्थानिवद्भावेन साचकत्वं भवति तेन दुर्वचनं प्राप्नोति आटितत् निलोपस्य उदाहरणमिदम् आटितत् धातुः कः अटधातोः णिच् प्रत्ययः णिजन्तात् लुङ् अच अट अट अटपटगतौ इति धातुः
अट धातो निच प्रत्यय निचि प्रत्यय धातु किं भवति आटि उपधायाः अकारस्य दीर्घो भवति वृद्धिर्भवति अतः उपधायाः आटि इति धातोः लुङ् लकारः भवति इदानीं किं भवति अग्रे आटि आट् धातुः निच् इकारः चङ् एवं वा स्थाने चङ् प्रत्ययः भवति लुङ्लकारस्य इप् तस्य इकारस्य लोपः जातः इतश्च इति इदानीं चङ् प्रत्यये परे किं भवति द्वित्वं चङि पूर्वं किं भवति नेरनिटि इति सूत्रेण इकारस्य लोपः जायते अनिडादौ आर्धधातुके परे नेः लोपो भवति इति सूत्रार्थः नेः अनिटि अनिडादौ आर्धधातुके अयं चङ् प्रत्ययः आर्धधातुकसंज्ञकः अस्मिन् आर्धधातुके परे नेः इकारस्य लोपः भवति किं जातम् इदानीम् आट् अत् इदानीम् एवं जातः अवगतं वा इदानीं चङि इति द्विर्वचनम् उच्यते चङि परतः धातोः द्विर्वचनं भवति अनभ्यासस्य धातोः द्विर्वचनं किं स्यात् इदानीम् आकारस्य द्विर्वचनं प्राप्नोति अरे अजादेर् द्वितीयस्य इति खलु उच्यते यदि धातुः अजादिः तर्हि द्वितीय एकाच समुदायः द्विरुच्येत परन्तु द्वितीय एकाच नास्ति खलु इकारे लोपे जाते चङि परतः अजादिः धातुः परन्तु इकारः यः अस्ति नेः इकारः स लुप्तः लुप्तत्वात् द्वितीय एकाच समुदायः नास्ति इति कारणेन टी इत्यस्य द्विर्वचनं न प्राप्नोति आकारस्य एव द्विर्वचनं प्राप्नोति आट् आट् इति द्विर्वचनम् आट् आ इति द्विर्वचनं प्राप्नोति चेत् किं रूपं स्यात् आटत् इति रूपं स्यात् किम् इष्यते आटिटप् इति इष्यते किं करणीयं निलोपे अजादेर्द्वितीयस्य इति प्राप्नोति अजादेर्द्वितीयस्य इति न प्राप्नोति अस्माद् वचनात् भवति टी टी इति द्विर्वचनं प्राप्नोति इदानीम् द्विर्वचने इति द्विर्वचननिमित्तकः अजादिप्रत्ययः खलु चङ् चङ् निमित्तमेव खलु द्विर्वचनं भवति दुर्वचननिमित्ते अचि यो अजादेशः निलोपः स द्विर्वचने कर्तव्ये स्थानिवद् भवति इत्युक्ते अभ्यासस्य इकारः उत्तरखण्डस्य निलोपः आ टी टि इति द्विर्वचनं भवति आ टि टत् इति रूपम् अवगतं वा सो पहले द द्विर्वचन द्वित्व करके उसके बाद नेरनिटि से नहीं नीलोप करना है पहले आप नीलोप कर देंगे इकार का लोप हो गया नेरनिटि अब दुर्वचनम प्राप्त नहीं हो सकता था तो उसके लिए दुर्वचनेटि का आश्रय किया हमने ओके देखिए अब हमारे पास द्वितीय एकाच समुदाय नहीं है आप अगर स्थानिवत भाव से लेकर आएंगे तो हम टी टी ये दुर्वचन कर पाएंगे तो दुर्वचनेटि कहेगा कि देखिए मैं तो द्विवचन का स्थानिवत भाव द्विवचन स्थानिवत भाव तो मैं करूंगा परंतु वो केवल द्विवचन करने मात्र पर रहेगा हाँ आप द्विवचन कर लेंगे तो दूसरा जो इकार का लोप जो है वो हो जाएगा उसका अपना आप पुनः आपको नेरनिटी नहीं वो आदेश रूप ही रहेगा ओके आदेश जो हमने नेरनिटी किया है उसको पुनः दोबारा दोहराने की जरूरत नहीं है वो द्विर्वचनेटि जो है वो केवल द्विर्वचन मात्र करने पर उसको स्थानीय रूप में ले आएगा ओके द्विर्वचन के करते ही वो हटा देगा दूसरा आदेश रूप को ही रख देगा अवगतम वा गोकर्णे गणेशः एवं कृतवान् रावणस्य विषये अब संध्या वंदन करके आए तब तक मैं रहूंगा ऐसा था ना कुछ कथा हाँ परंतु वो देर हो जाता है तो उसको रख देता है वापस तो ऐसे ही यहाँ पर आप द्विर्वचन करने पर रहे करने तक जो है स्थानीय रूप द्विर्वचन के करते ही वो रख देगा एवं अस्ति आठ टत् इदम् निलोपस्य उदाहरण निलोपः आठ टत् अटतेः निचि लुङि चङि निलोपे कृते
तस्य स्थानिवत्वात् अजादेर द्वितीयस्य इति टी शब्दस्य द्विर्वचनम् इदानीं भवति स्थानिवद्भावात्। यदि द्विर्वचने इति सूत्रं न स्यात् तर्हि आटिटत् इति रूपं कर्तुम् अशक्यते, कर्तुं न शक्यते, क्षम्यते, अशक्यं स्यात्। अस्तु अग्रे चक्रतुः यणादेशस्य उदाहरणमिदं। चक्रतुः धातुः कः? डुक्रिङ् इति धातोः लिट्लकारः। एकवचनं किं भवति? चकार। चकार, साधु, चकार, चक्रतुः, चक्रुः। इदानीं किं भवति? कृ इति धातोः अतुस्, एवं वा? कृ इति धातुः, तस्मात् अतुस् प्रत्ययः। इदानीम् अतुस् प्रत्यये परे यणादेशः प्राप्नोति। यणादेशे कृते किं भवति? क्र इति भवति। इदानीं लिटि धातोरनभ्यासस्य इति दुर्वचनकर्तव्ये, दुर्वचने कर्तव्ये, अजैव नास्ति, दुर्वचनं कुत्र स्यात्? दुर्वचनेचि, दुर्वचनेचि इति आश्रिते यणादेशः स्थानिवद्भवति। कृ कृ अतुस्। उत्तराखण्डस्य ऋकारस्य पुनः यणादेशः नार्मली जो ये जो संधि का सूत्र है, संधि का सूत्र अंत में करते हैं ना, इको एनर्जी क्यों पहले करना चाहिए? नहीं, वो अल्पापेक्षत्वात् अंतरंगम भवति। वो आपको द्विवचन के लिए रुकेगा नहीं, द्विवचन करने तक आपको रुकेगा नहीं, क्योंकि वो संधि है। प्रत्यय और धातु के बीच में जो संहिता है वो नित्य है ना। धातु प्रत्ययोर मध्ये या संहिता सा नित्या वर्तते खलु। संहिते एकपदे नित्या, एकस्मिन् पदे संहिता नित्या भवति। एकपदं नाम किम्? धातुप्रत्ययोर् मध्ये या संहिता तदेव खलु, तेषां सन्निकर्ष एव खलु संहिता। इत्युक्ते कृ अतुस् इत्यस्य इति अवस्थिते झटिति किं प्राप्नोति? इदानीं यणादेशस्य कृते अजादि प्रत्ययः अपेक्षितः, सः द्विर्वचनस्य निमित्तमस्ति वा, लिट्लकारस्य सम्बन्धी अस्ति वा, कित् अस्ति वा, नास्ति वा, किमपि न पश्यति। एवं वा? अन्तरङ्गम्। तदनन्तरं किं भवति? अभ्यासस्य ऋकारस्य उरत् इति सूत्रेण अकारादेशः भवति। कर् क्र अतुस्। तदनन्तरं कर् इति रेफस्य हलादिशेषः इति लोपः, ककारस्य कुहोश्चुः इति चवर्गादेशः, च क्र अतुः चक्रतुः इति रूपम्। अवगतं वा? अत्रापि यणादेशः किम् अस्ति, स्थानिवद्भावं प्राप्नोति, यणादेशः स्थानिवद्भवति, तेन द्विर्वचनं सिद्ध्यति। यणादेशः द्विर्वचनं बाधते स्म, द्विर्वचनं कर्तुं तत्र अवरोधं जनयति स्म। इदानीं द्विर्वचने चेत् सूत्रेण स्थानिवद्भावे कृते पुनः ऋ अज् भवति, तेन द्वित्वं सुलभं। चक्रतुः एवं चक्रुः। इत्यस्य उदाहरणं चक्रतुः चक्रुः। करोतेः अतुसि उसि च, चक्रुः इत्यत्र उस्। अत्र यणादेशे कृते अनचकत्वात् दुर्वचनं न स्यात्, स्थानिवद्भावात् भवति। अवगतं वा? अग्रे निनाय निनय। नी इति धातोः रूपाणि अयादेशः आयादेशश्च। अत्र निनाय निनय इति लिट्लकारस्य रूपं कदा भवति? एवम् उत्तम पुरुष एकवचन। रूपाणि वदतु। निनाय निन्यतुः, निन्यतुः, निन्युः, निनयित, निन्यतुः, निनेत, निन्यतुः, निनाय निनय, निन्निव, निन्निम इति रूपम्। एवं वा? उत्तमपुरुषस्य एकवचने निनाय निनय। एतद् रूपद्वयं कथं भवति पश्यामः।
लिट धातो हाँ नलोत्तमो वा साधु साधु उत्तम पुरुष से एक वचन नी नल नलोत्तमो वा इति वा नित्वं भवति उत्तम नल कथम भवति नालोत्तम इति जाता नलोत्तमो वा इति वा नित्वं भवति गोतो नित नलोत्तमो वा इति क्रमः गोतो नित इति सूत्रात् नित इति अनुवर्तते उत्तम नल वा नित भवति इत्युक्ते विकल्पेन वृद्धिं कारयति प्रयोजयति यदा वृद्धिर्भवति तदा नै अल अ अस्य एचोयवायावः इति आयादेशः कृतः नाय अ इदानीं लिटि धातोरनभ्यासस्य इति दुर्वचनं क्रियते रूपं किं स्यात् ननाय इति स्यात् एवं वा ननाय इति स्यात् दुर्वचनं किं भवति नाय नाय इति दुर्वचनं भवति दुर्वचने कृते हलादिशेषादि अभ्यासकार्याणि कृते ननाय इति रूपं किम् इष्यते निनाय इति निनाय कथं कर्तव्यम् इदानीम् अत्र अजादिप्रत्ययं निमित्तीकृत्य दुर्वचनं प्राप्नोति एवं वा दुर्वचननिमित्तकः अजादिप्रत्ययः णल् तस्मिन् परे यः अजादेशः आयादेशः सः स्थानिवत् भवति आयादेशः स्थानिवत् भवति इत्यस्य कः अर्थः नै इति दुर्वचनं प्राप्नोति नै नै अभ्यासस्य ह्रस्वः भवति ऐकारस्य ह्रस्वः किं स्यात् इकारः सूत्रं सूत्रं अवगतं वा निनाय एवं निनय यदा नी धातोः नल् वाण् नित् भवति इति सूत्रेण यदा नित् नास्ति तदा गुणो भवति ने तस्य अजादेशः भवति नै अ इदानीं लिटि धातोरनभ्यासस्य इति दुर्वचने कर्तव्ये स्थानिवत् भवति इत्युक्ते ने ने इति दुर्वचनं पुनः तस्य ह्रस्वः अभ्यासे उत्तरखण्डस्य अयादेशः निनय इति रूपं निनाय निनय अयादेशः आयादेशः उदाहरणम् एवं लुलाव लुलव लू इति धातोः नल् अस्य यदा नित्वं भवति तदा वृद्धिर्भवति लौ आवादेशः लाव् द्विवचनं पुनः लौ लौ अ उत्तरखण्डस्य आवादेशे अभ्यासस्य ह्रस्वे च लुलाव इति रूपम् अवगतं वा यदा नित्वं नास्ति तदा गुणो भवति तस्य अवादेशः प्राप्नोति लव् इति रूपं भवति तस्य द्विवचने कर्तव्ये स्थानिवद्भावात् लो लो अ इति स्थितिः उत्तरखण्डस्य अवादेशः पूर्वस्य ह्रस्वः लुलब् अ लुलव लुलाव लुलव इति रूपम् अवगतं वा अय् अव् आय् आवादेशाः प्रयोजनम् इत्युक्तम् अय् अव् अय् आय् अनयोः निनय निनाय इति अव् आव् इत्यनयोः लुलव लुलाव इति नयतेः लुनातेश्च उत्तमे नलि गुणे कृते वृद्धौ च अय् अव् आय् आव् आदेशाः तेषां स्थानिवत्वात् ने नै लो लौ इति द्विवचनं भवति अवगतं वा इदानीम् अस्मिन् सूत्रे दुर्वचने एव कर्तव्ये स्थानिवत् भवति इत्युक्तं खलु दुर्वचननिमित्ते अजादौ प्रत्यये परे अजादेशः स्थानिवत् भवति दुर्वचने एव कर्तव्ये इत्युक्तम् इदानीं यदि दुर्वचने एव कर्तव्ये इति कालस्य अवधारणं नास्ति इति मन्यामहे इत्युक्ते रूपादिदेशः न अयम्
अथवा रूपादिदेशः तस्य अनियतकालः सदा तिष्ठति इति मन्यामहे। तदा कः दोषः स्यात्? दुर्वचने कर्तव्ये, दुर्वचने एव कर्तव्ये इति अस्ति वा? तद् यदि नास्ति इति मन्यामहे तदा किं स्यात्? जग्ले मम्ले अत्र श्रवणम् आकारस्य न भवति। किमस्ति अत्र जग्ले मम्ले इत्यत्र किमस्ति? धातुः कः? ग्लै हर्षक्षये, म्लै गात्रविनामे इति अनयोः धातोः लिट्लकारे एकवचनं, प्रथमपुरुष एकवचनं जग्ले। आदेच उपदेशेशति इत्यनेन आत्वं भवति ग्ला म्ला इति, एवं वा? आत्वे कृते ग्ला इत्यस्य एष् लिटि धातोरनभ्यासस्य इति द्विवचनं। एष् प्रत्ययः कः? आत्मनेपदे ता, तस्य स्थाने एष्, लिटस्तझयोः एषिरेच् इत्यनेन सूत्रेण एष्, ता इत्यस्य स्थाने एष्, अस्मिन् एषि परे द्विवचनं प्राप्नोति ग्ला ग्ला इति द्विवचनम्, एवं वा? इदानीम् अस्मिन् एषि परे किं जातम्? आदेच उपदेशेशिति इति आत्वं, नाम किमपि प्रत्ययः अपेक्षितः, अशिति इति उच्यते खलु। अस्मिन् एषि परे अजादेशः कृतः, स अजादेशः दुर्वचनस्य दुर्वचने कर्तव्ये एव स्थानिवति इत्युक्तम्। सरि, अस्तु, उदाहरणानि समापयामः, प्रक्रियां समापयामः, अनन्तरं पश्यामः। लिटिधातोरनभ्यासस्य इति दुर्वचनं ग्ला ग्ला, अभ्यासकार्याणि ह्रस्वः, लकारस्य लोपः हलादिशेषः, गकारस्य कुत्वं ज, ज ग्ला ए इति स्थितिः। अग्रे किं भवति? आतो लोप इति च, आकारस्य लोपः, जग्ले इति रूपम्। एवं म्लाम्ला मम्ला, आकारस्य लोपः मम्ले इति रूपम्। इदानीं यदा कालावधि परिग्रहार्थं दुर्वचनग्रहणं न क्रियते, द्वितीयदुर्वचनग्रहणं यदि नास्ति, दुर्वचने एव कर्तव्ये इति नोच्यते, तदा दुर्वचने कृते अपि उत्तरकालमपि स्थाने रूपं प्रसज्येत। इत्युक्ते अत्र अन्यथा लिखितं मया, क्षम्यताम्। आतो लोपेटि चेति अन्ते न भवति, आदौ एव भवति, क्षम्यताम्। आदौ एव भवति, आतो लोपेटि च इति आतो लोपः पूर्वं भवति, ग्ल इति जायते, ग्ल इति जाते द्विर्वचनं, तदा लिटिधातोरनभ्यासस्य इति द्विर्वचनं प्राप्नोति इति द्विर्वचनं क्रियते, यथा पाधातुमध्ये कृतम्। इदानीं द्विर्वचने एव कर्तव्ये स्थानिवद्भावः इति नोच्यते, तदा द्विर्वचने कृते अपि आकारः स्यात्, ग्ला ग्ला एषिति स्यात्, तदा आकारस्य एकारेण सह किं स्यात्? वृद्धिरेचि इति कृत्वा जग्लै इति रूपं स्यात्, जग्ले इति रूपमिष्यते, एवं वा? वृद्धिरेचि, पुनः वदामि, इदानीं ग्ला इति धातुः आकारान्तः, एवं वा? आदेचोपदेशेशिति सर्वं कृतम्। इदानीम् आतोलोप इति च इति आकारलोपः जायते, किं जातं? ग्ल इति जातं। ग्ल इत्यस्य द्विर्वचनं भवति वा? न भवति। द्विर्वचनेचि, द्विर्वचनेचि इत्यत्र अयं नियमः नास्ति, केवलं द्विर्वचने कर्तव्ये स्थानिवत् इत्यस्य इति अंशः नास्ति। अजादि दुर्वचननिमित्तकः अजादिप्रत्यये परे यो अजादेशः सः स्थानिवत् भवति इति सूत्रार्थः। दुर्वचने एव कर्तव्ये इति नास्ति। किं भवति? ग्ला ग्ला इति दुर्वचनं भवति। दुर्वचने एव कर्तव्ये इति नास्ति इति चेत् पुनः आकारलोपः न भवति, एवं वा? द्वितीयस्य आकारस्य श्रवणं भवति, ज ग्ला ए इति स्थितिः। ज ग्ला ए इदानीं किं भवति? आकारे ऐकारे अनयोर्मध्ये किं कार्यं प्राप्नोति? आकार ऐकारयोर्मध्ये
रूपम स्यात् जग्लै इति किम् इष्यते जग्ले इति इष्यते द्विर्वचने एव कर्तव्ये इति अंशः यदि नास्ति तदा उत्तरखण्डस्य आकारस्य लोपः न स्यात् कृतस्य आकार लोपस्य स्थानिवद्भावात् पुनः तत्र पुनः रूपता स्वरूपता प्रापिता खलु अतिदेशेन आकारलोपः आतोलोप इति चैतन्येन जातः आदेशे कृते पुनः दुर्वचने चि पुनः स्थानिरूपम् आपद्यते इत्युक्तम् पुनः स्थानिरूपम् आपद्यते इत्यस्य कः अर्थः आकारलोपः पुनः न भवति इत्यर्थः स्यात् अतः दुर्वचने कर्तव्ये इति अंशः अपि योजनीयः दुर्वचने एव कर्तव्ये स्थानिवद्भावः भवति कृते दुर्वचने स्थानिवद्भावः नास्ति इत्यर्थः अवगतं वा अयं दुर्वचने एव कर्तव्ये इति अंशः अस्ति अतः आकारस्य श्रवणं न भवति नो चेत् आकारस्य श्रवणं स्यात् आकारस्य श्रवणं नाम वृद्धिरेचिरूपेण ऐकाररूपेण स्यात् अवगतं वा जग्ले मम्ले दुर्वचननिमित्ते इति उक्तम् अजादौ प्रत्यये परे अजादेशः स्थानिवत् स्यात् दुर्वचने एव कर्तव्ये इति सूत्रार्थः यदि अचीत्यस्य दुर्वचननिमित्तम् इति विशेषणं नास्ति तदा अजादौ प्रत्यये परे किं भवति अजादौ प्रत्यये परे दुर्वचने कर्तव्ये स्थानिवत् भवति अजादेशः इति सूत्रार्थः स्यात् किं दोषः कुत्र दोषः भवति दुद्युषति इत्यत्र दोषः भवति अत्र किमस्ति दोषः ऊठि यणादेशो न स्थानिवत् भवति कुत्र इति पश्यामः दुद्युषति इति कस्य धातोः रूपमिदं दिव इति धातोः सन्नन्तात् लट् दिवेः सन्नन्तात् लट् दिवधातोः सन् तस्मात् लट् प्रत्ययः दुद्युषति कथं भवति दुद्युषति दिव् प्लस् सन् इति स्थितिः दिव् अस्माद्धातोः सन् सनीवन्तर्दभ्रजदम्भुष्य स्वीयूर्णु भरज्ञपि सनाम् इति सूत्रेण तत्र विकल्पेन इडागमः भवति यस्मिन् पक्षे इट् नास्ति तस्मिन् पक्षे इदं रूपं दुद्युषति इति यदा स इडागमः न भवति दिव् सन् इति स्थितिः दिव् सन् इति स्थिते इकारः समीपे अस्ति व्यञ्जनस्य एवं वा दिव् इको झल् हलन्ताच्च इक् समीपात् यः हल् तस्मात् परस्य झलादिस्सन् कित् स्यात् इति सूत्रार्थः इको हलन्ताच्च इको झल् हलन्ताच्च इकः समीपः यः हल् समीपः हल् तस्मात् परस्य झलादेः सनः कित्त्वं स्यात् झलादिस्सन् कित् भवति इडागमः न भवति इति कारणेन झलादिः अतः सन् कित् भवति सन् कित् अस्ति इति कारणेन पुनः अत्र इकारस्य गुणो न भवति देव् इति न भवति दिव् सन् इत्येव स्थितिः अग्रे किं भवति कित्त्वमपि उक्तं तदा चोषूडनुनासिके च इति सूत्रं चकारवकारयोः चकारः ऊट् इति आगमः भवति कदा कितिङिति झलादौ कितिङिति तेन झलादौ कितिङिति झलादि सन् अस्ति कित् च अस्ति अतः वकारस्य स्थाने ऊकारादेश ऊट् दि ऊ सन् इदानीम् इकार उकारयोर्मध्ये किं भवति इको यणचि इति यणादेशः भवति एवं वा यणादेशः द्यू स इति स्थितिः एवं वा द्यू स इति स्थितिः इदानीम् अजादेशः जातः कुत्र इकोयणचि इति एवं वा अजादेशः जातः इकोयणचि इति इदानीं सन्नन्तस्य द्विर्वचनं भवति कुत्र द्यूस इत्यस्य सन्न्यङ्गोः इति द्विर्वचनं प्राप्नोति सन्न्यङ्गोः इति द्विर्वचनं प्राप्नोति
तस्य अर्थः कः सन्नन्तस्य यङ्गन्तस्य च दुर्वचनं भवति इति सूत्रार्थः सन्नन्तस्य यङ्गन्तस्य अनभ्यासस्य धातोः दुर्वचनं भवति इति सूत्रार्थः इदानीं सन्नन्तं द्यूस् अस्य दुर्वचनं प्राप्नोति इदानीं दुर्वचने अचि इति नास्ति केवलम् अजि अचि परतः अजादेशः अस्मिन् अचि परतः अजादेशः जातः खलु ऊकारे परे इकारस्य यणादेशः जातः अचि परतः अजादेशः एवं वा द्विर्वचने कर्तव्ये स्थानिवत् भवति किं स्यात् द्विर्वचनं प्राप्नोति वा इदानीं सन्नन्तस्य द्विर्वचनं अजादौ प्रत्यये परे अजादेशः द्विर्वचने कर्तव्ये स्थानिवत् भवति इति सूत्रार्थः स्यात् तदा स्थानिवद्भावात् किं स्यात् इकारस्य द्विर्वचनं प्राप्नोति दि इति इत्यस्य दि दि इति द्विर्वचनं प्राप्नोति किम् इष्यते द्यु द्यु इत्येव इष्यते अतः दुद्यूषति इति रूपम् इष्यते रूपं पश्यामः किं प्राप्नोति द्यूस् इति द्विर्वचनं अस्य द्यूस् द्यूस् इति द्विर्वचनं अभ्यासकार्याणि कृत्वा दु द्यूस् इति स्थितिः आदेशप्रत्ययोः दुद्यूष शप्तिप् दुद्यूषति एवं वा अत्र ऊट् द्विर्वचनस्य निमित्तं न भवति एवं वा अयम् ऊट् द्विर्वचनस्य निमित्तं नास्ति परन्तु अजादेशस्य निमित्तमस्ति एवं वा कोयणचैत्यस्य निमित्तमस्ति द्विर्वचने कर्तव्ये स्थानिवद्भवति इति चेत् अत्र अत्रापि यदि तत्र यदि द्विर्वचननिमित्तत्वेन न अचि विशेष्यते ऊढिपरतः यः यणादेशः तस्यापि स्थानोद्भावः स्यात् एवं च अभ्यासरूपं विवर्णान्तं श्रूयेत इकारान्तम् अभ्यास इकारान्तो अभ्यासः स्यात् दी दी इति द्विर्वचनं स्यात् किम् इष्यते द्यू द्यू इति इष्यते न प्राप्नोति द्विर्वचननिमित्तात् अचि अच् परिग्रहे तु द्यू इत्यस्य द्विर्वचनं भवति द्विर्वचननिमित्त अच् परिग्रहे द्विर्वचन इति शब्दस्य यदि परिग्रहः क्रियते तस्य अचि इत्यनेन विशेषणमपि क्रियते अजादिद्विर्वचनं नाम अजादो दुर्वचने परे नाम द्विर्वचनस्य निमित्तम् अजादिप्रत्ययः स्यात् अत्र अजादिरस्ति परन्तु द्विर्वचनस्य निमित्तं नास्ति ऊकारः सन्नन्तस्य द्विर्वचनम् इति उच्यते ऊकारः अजादेशस्य निमित्तमस्ति परम् ऊकारः द्विर्वचनस्य निमित्तं नास्ति द्विर्वचने इति अचः विशेषणं यदा भवति तदा अत्र दोषः न भवति नो चेत् अत्रापि दोषः स्यात् द्विर्वचननिमित्ता अच् परिग्रहे तु द्यू इत्यस्य द्विर्वचनं भवति तत्र हलादिशेषह्रस्वत्वयोः दुद्यूषति इति अभ्यासरूपम् उकारान्तं सिद्ध्यति अभ्यासे उकारान्तता सिद्ध्यति नो चेत् दिद्यूषति इति रूपं स्यात् उत्तरस्य ऊट् भवति पूर्वस्य तु तावत् इकारः एव स्थानिवद्भावेन स्यात् दिद्यूषति इति स्यात् दुद्यूषति इति इष्यते अवगतं वा ये जो उदाहरण में ऊट ये द्विर्वचन के लिए निमित्त नहीं है हाँ अजादेश का तो निमित्त है हाँ अजादेश का निमित्त है पर द्विर्वचन के द्विर्वचन का निमित्त नहीं है हाँ सूत्रकार महान सूक्ष्मवती है अस्ति अतः सर्वं विचिन्त्य करोति सूत्रकार सूत्र खलु द्विर्वचने इति पदम् अच्छब्दस्य अच्पदेन सह विशेष विशेषण भावं प्राप्नुयात् तेन अत्र दोषः न स्यात् इति सर्वं विचिन्त्य करोति सूत्रं महान् सूक्ष्ममतिः सूत्रकारः दुद्यूषति इति अवगतं वा अग्रे अचि इति किं द्विर्वचने इत्यस्य प्रत्युदाहरणं दृष्टं यदि अत्र अचि इति पदं नास्ति अजादेशः स्थानिवद्भवति द्विर्वचने कर्तव्ये अथवा दुर्वचननिमित्तकः दुर्वचननिमित्ते प्रत्यये परे अजादेशः स्थानिवद्भवति द्विर्वचने कर्तव्ये इति स्यात् अजादि इति विशेष्यं नास्ति इति मन्यामहे
तदा किं स्यात् जेघ्रीयते देध्मीयते इत्यादिषु दोषः स्यात्। अत्र किमस्ति ईघ्राध्मोः यङि च इति ईकारादेशः तस्य स्थानिवद्भावात् आकारस्य दुर्वचनं स्यात् अजग्रहणान् न भवति इत्युक्तं कथमिति पश्यामः। जेघ्रीयते देध्मीयते इति अत्र घ्रा इति धातोः यङ् प्रत्ययः क्रियते घ्राधातोः यङ् अस्य यङि प्रत्यये परे ईघ्राध्मोः इति ईत्वं करोति ईत्वं भवति ईत्वं विधीयते घ्राधातोः ध्माधातोश्च यदि ध्माधातुः अस्ति तर्हि ध्मीय इति धातुः घ्राधातुश्चेत् घ्रीय इति धातुः अवगतं वा ईघ्राध्मोः घ्रा अन्यत् ध्मा अनयोः धातोः अथवा अनयोरङ्गस्य ईकारादेशो भवति यङि एवं च घ्रीय इति जातः इदानीं संयङोः इति दुर्वचनं घ्रीय घ्रीय इति दुर्वचनं तत्र अत्र पुनः टङ्कणे दोषः घ्रीय इति भवति घ्रीय घ्रीय इति धातुः दुर्वचनं दुर्वचने जाते अभ्यासकार्याणि किं किं भवति हलादिशेषः रेफा गच्छति घकारस्य कुहोश्चुः इति कुहोश्चुः इति कुत्वं कुहोश्चुः इति चुत्वं तदनन्तरम् अभ्यासे चर्चा जिघ्रीय अस्य जिघ्रीय इति धातौ अग्रे किं भवति गुणो यङ्लुकोः इति सूत्रं वर्तते यङि यङ्लुगन्ते च अभ्यासस्य गुणो भवति इति सूत्रम् अष्टाध्यायी वर्तते वा तत्र कृपया तत् सूत्रं पश्यन्तु गुणो यङ्लुकोः इति सूत्रम् अभ्यासस्य सप्तमाध्यायस्य चतुर्थे पादे सूत्रमिदं वर्तते अन्ते अन्ते सप्तमाध्यायस्य चतुर्थपादस्य अन्ते 7482 गुणो यङ्लुकोः इति सूत्रम् यङ्लुकोः इत्यत्र द्विवचनमस्ति अस्ति वा यङ्लुकोः सप्तमे द्विवचनं यङि यङ्लुकि च इत्यर्थः यङि परतः यङ्लुकि च परतः अभ्यासस्य इति अनुवर्तते अत्र लोपो अभ्यासस्य इति अभ्यासस्य इति प्रकरणं तत् तत्र अभ्यासस्य यङि यङ्लुकि च परे गुणो भवति अत्र अभ्यासः कः तस्य ह्रस्वे जाते जि तस्य पुनः गुणो भवति जे जेघ्रीय जेघ्रीयते इति रूपम् आत्मनेपदं ङित् यङ् ङित् अस्ति अतः आत्मनेपदं प्राप्नोति जेघ्रीयते इति रूपम् इदानीम् अत्र यङ् प्रत्यये मे यकारोत्तर अकारः कथं लुप्यते न लुप्यते न लुप्यते अत्र टङ्कणे दोषः जातः स्मितम् न लुप्यते अकारः न लुप्यते न गच्छति मध्ये शप् अस्ति तस्य अतोगुणे इति पररूपं जेघ्रीयते इत्यत्र इदानीं पश्यन्तु अचि इति विशेषणं नास्ति इति मन्यामहे यङन्तस्य दुर्वचनं भवति एवं वा यङन्तस्य दुर्वचनं भवति अत्र अजादेशः कः ईकारः ईघ्राध्मोः इति एवं वा दुर्वचनस्य निमित्तं यङ् अस्मिन् यः अजादेशः सः स्थानिवत् स्यात् इत्युक्ते आकार स्यात् तस्य दुर्वचनं भवति इति चेत् घ्राघ्रा इति दुर्वचनं स्यात् एवं वा अभ्यासे किं स्यात् तदा जघ्रीयते इति स्यात् किमिष्यते जेघ्रीयते अचि इति पदं नास्ति चेत् अयं दोषः स्यात् दुर्वचनस्य निमित्तं यद्यपि अस्ति सन्नन्तं यङन्तं च दुर्वचनस्य निमित्तमस्ति परन्तु अत्र अजादेशः अपि यङ् निमित्तकः एव परन्तु अयं यङ् प्रत्ययः अजादि नास्ति प्रत्ययः अपि अजादि स्यात्
परतः अजादेशः एव स्यात् अयं प्रत्ययः अजादि प्रत्ययः दुर्वचनस्य निमित्तं स्यात् दुर्वचने एव कर्तव्ये स्थानिवत् भवति सर्वं तत्रैव अस्ति एतावान् नियमाः एतावन्तः नियमाः अजादि दुर्वचन निमित्ते प्रत्यये परे अजादेशः स्थानिवत् भवति दुर्वचने एव कर्तव्ये इति परन्तु अत्र दुर्वचनस्य निमित्तम् अस्ति परन्तु अजादि प्रत्ययः नास्ति अतः स्थानिवत् न भवति घ्री इत्येव दुर्वचनं जे घ्रीयते देध्मीयते अवगतं वा एतेन इदं सूत्रं परिसमाप्तम् ईघ्राध्मोः इति यङि ईकारादेशः तस्य स्थानिवद्भावात् आकारस्य दुर्वचनं स्यात् अस्माद् वचनात् न भवति जे घ्रियते एवं देध्मीयते अस्तु वा सर्वं अवगतं वा इदं सूत्रम् अस्तु अत्र वर्गं परिसमापयामः धन्यवादः धन्यवादः